इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। नेताजी इत्युपाधिना विभूषितस्य सुभाषचन्द्र बोस वर्यस्य जन्मजयन्त्यावसरे अद्य राष्ट्रेण पराक्रम दिवसः आचर्यते। प्रधानमन्त्रिणा नरेन्द्रमोदिना च सुभाषचन्द्र बोस वर्येण प्रेरितो भूत्वा विश्वस्य तृतीया बृहत्तमा अर्थव्यवस्था भवितुं देशस्य प्रतिबद्धता पुनरुच्चारिता। विदेशमन्त्री डॉ जयशंकरेण प्रोक्तं यत् संयुक्तराज्यामेरिकां समेत्य विदेशेषु निवसताम् अवैधभारतीयानां वैधप्रत्यागमन विषये भारतस्य स्थितिः स्पष्टा अस्ति। रेल विभागेन मौनी अमावस्यायाः शुभावसरे महाकुम्भक्षेत्रे भक्तानां समायोजनाय सार्धैकशताधिकानां विशिष्ट रेलयानानां प्रचालनस्य व्यापकयोजना निर्मिता अस्ति। अपि च इण्डोनेशिया मास्टर्स बैडमिण्टन प्रतियोगितायां पुरुष एकल स्पर्धायां भारतस्य लक्ष्यसेनः पराजितः। अथ वार्ताः विस्तरेण। नेताजी इत्युपाधिना विभूषितस्य सुभाषचन्द्र बोस वर्यस्य जन्मजयन्त्यावसरे अद्य राष्ट्रेण पराक्रम दिवसः आचर्यते। अस्मिन् अवसरे प्रथमवारं भारतस्य अप्रतिमनेतृषु अन्यतमस्य सुभाषचन्द्र बोस वर्यस्य जन्मस्थाने कटकनगरस्य ऐतिहासिक बाराबती दुर्गे अद्य समारभ्य दिनत्रयं यावत् पराक्रम दिवसः इत्युत्सवः आयोज्यते। सम्पूर्णदेशात् बोसवर्यस्य स्मृतयः आनीताः कटकनगरस्य समारोहस्थले प्रदर्शिताः च सन्ति। ललितकला संस्थानेन आयोजितायां प्रदर्शिन्यां बोसवर्यस्य बहूनि सुन्दराणि बृहच्चित्राणि अपि समाविष्टानि। बोसवर्यं संस्मरता प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य सुभाषचन्द्र बोस वर्येण प्रेरितो भूत्वा विश्वस्य तृतीया बृहत्तमा अर्थव्यवस्था भवितुं देशस्य प्रतिबद्धता पुनरुच्चारिता। बोसवर्यस्य 88अधिकैकशततमे जन्मजयन्त्यावसरे दृश्य संवाद सन्देशमाध्यमेन प्रधानमन्त्रिणा प्रोक्तं यत् देशवासिभिः विकसित भारतस्य लक्ष्यं साधयितुं प्रयासः विधातव्यः। साथियों, नेताजी ने देश की स्वतंत्रता के लिए आजाद हिंद फौज बनाई। इसमें देश के हर क्षेत्र, हर वर्ग के वीर और वीरांगनाएं शामिल थी। सबकी भाषाएं अलग अलग थी, लेकिन भावना एक थी, देश की आजादी। यही एकजुटता आज विकसित भारत के लिए भी बहुत बड़ी सीख है। तब स्वराज के लिए हमें एक होना था, आज विकसित भारत के लिए हमें एक रहना है। श्री मोदी प्रोक्तवान् यत् जनाः स्वीयं सौविध्यक्षेत्रं परित्यज्य बहिरागच्छेयुः। अपि च सुभाषवर्येण सदृशं दक्षतायां ध्यानं प्रयच्छन्तः उत्कृष्टताम् आत्मगतं कुर्युः, येन देशस्य स्वतन्त्रतायै कष्टानि स्वीकृतानि। आज देश में, विश्व में हर तरफ भारत की प्रगति के लिए अनुकूल माहौल है। दुनिया भारत की ओर देख रही है कि कैसे हम इस 21वीं सदी को भारत की शताब्दी बनाते हैं। और ऐसे महत्वपूर्ण कालखंड में हमें नेताजी सुभाष की प्रेरणा से भारत की एकजुटता पर बल देना है। हमें उन लोगों से भी सतर्क रहना है जो देश को कमजोर करना चाहते हैं, जो देश की एकता को तोड़ना चाहते हैं। विश्वे देशस्य विवर्धमानाम् उन्नतिम् अधिकृत्य प्रधानमन्त्री अवदत् यत् देशस्य प्रगतिं प्रति अनुकूलं वातावरणम् अस्ति, तथा च विश्वं भारतं प्रति अवलोकयति। अत्रान्तरे राष्ट्रपतिः द्रौपदी मुर्मुवर्या, उपराष्ट्रपतिः जगदीप धनखडः, अनेके नेतारः च सुभाषचन्द्र बोस वर्यस्य जन्मजयन्त्यावसरे तस्मै श्रद्धाञ्जलिम् अर्पितवन्तः। सामाजिक सन्देश पटले राष्ट्रपतिवर्या अवदत् यत् नेताजी भारतस्य स्वातन्त्र्य संग्रामस्य दृढतमेषु प्रेरक व्यक्तिषु अन्यतमः अस्ति। स्वस्य सन्देशे उपराष्ट्रपतिवर्या अवदत् यत् भारतस्य स्वातन्त्र्यस्य कृते तथा च आजाद हिंद फौज इत्यस्य निर्माणाय च सुभाषवर्यस्य अनुकरणीय समर्पणं तस्य असाधारण दृष्टेः शौर्यस्य च प्रमाणम् अस्ति। विदेश मंत्री डॉ जयशंकरः अवदत् यत् संयुक्तराज्य अमेरिकां समेत्य विदेशेषु निवसताम् अवैध भारतीयानां वैधप्रत्यागमन विषये भारतस्य स्थितिः स्पष्टा अस्ति। सः प्रोक्तवान् यत् भारतं तेषां पुनरागमनस्य स्वागतं समर्थनं करोति।
श्वः वाशिंगटन डीसी इत्यत्र वार्ताहरैः सह वार्तालापं कुर्वन् सः अकथयत् यत् भारतं विधिचलनशीलतायाः दृढतया समर्थनं करोति। कुशलाः प्रतिभाशालिनः च भारतीयाः वैश्विकरूपेण उत्तमान् अवसरान् प्राप्नुयुः इत्यपि इच्छति। We have a position on mobility, which is a principal position, applies to all countries. As a government, we obviously are very much supportive of legal mobility because we do believe in a global workplace. We want Indian talent and Indian skills to have the maximum opportunity at a global level. At the same time, we are also very firmly opposed to illegal mobility and illegal migration. We have always taken the view that if there are any of our citizens who are not here legally, if we are sure that they are our citizens, we have always been open to legitimate return to India. So it's not a position unique to the United States. भारत अमेरिका देशयोः मध्ये दृढसम्बन्धं प्रकाशयन् डॉ जयशंकरः सबलं प्रोक्तवान् यत् द्वयोः राष्ट्रयोः मध्ये विश्वासस्य अभिसरणस्य च स्तरः अतीव प्रबलः अस्ति। सः इदमपि रेखाङ्कितम् अकरोत् यत् द्वावेव देशौ वैश्विककल्याणस्य भावनां निभालयतः द्वैपाक्षिक सहभागित्वस्य निर्माणं कुर्वन्तौ स्वराष्ट्रहिताय च प्रतिबद्धौ स्तः इति। विदेशमन्त्री अवदत् यत् भारतेन सह व्यापारं पुनः समारब्धुं पाकिस्तानेन सह कः अपि वार्तालापः न विहितः। सः स्पष्टीकृतवान् यत् पाकिस्तानस्य सर्वकारेण एव 1920 भारतेन सह व्यापारं स्थगयितुं निर्णयः स्वीकृतः आसीत्। 2019 में जो निर्णय लिए गए कि भारत के साथ व्यापार नहीं करना, वो उनके साइड से था। हमारी जो चिंता जो थी, शुरू से हमारा हित था कि हमें MFN स्टेटस मिले, कि हम पाकिस्तान को MFN स्टेटस देते थे, वो हमको देते नहीं थे। तो आज पिछले साल के बाद ऐसी कोई पाकिस्तान के साथ बैठ के ऐसी कोई बात नहीं हुई व्यापार के बारे में, ना उनके यहाँ से कोई ऐसा इनिशिएटिव आया है। जो ड्रग्स के बारे में जो आप कह रहे हैं, वो तो सबको जानकारी है इसमें कि वहां से ड्रग्स काफी संख्या में आते हैं और ये चिंताजनक विषय है। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सम्प्रति महाकुम्भ सम्बद्धाः वार्ताः श्रूयन्ताम् अस्माकं सहयोगिना कृष्ण प्रसादेन सह। अथ कुम्भवार्ताः। उत्तरप्रदेशस्य प्रयागराजनगरस्य महाकुम्भक्षेत्रे राष्ट्रियस्तरस्य खादीप्रदर्शनी अभ्यागतान् आकर्षयति। अस्मिन् वर्षे महाकुम्भनगरे विद्यमानं खादी इण्डिया इत्यस्य शिविरं स्थानीयशिल्पेषु, वस्त्रोद्योगेषु, स्वदेशीय उद्यमेषु च भारतस्य समृद्धां परम्परां प्रदर्शयति, यद्धि खादी विषये केन्द्रितमस्ति। मण्डपं परम्परायाः सुस्थिरतायाः, शिल्पकौशलस्य च एकीकरणं प्रकाशयति, येन एकतायाः प्रोत्साहने, सांस्कृतिकमूल्यानां संरक्षणे च खादी इत्यस्य भूमिकायाः विषये गहनदृष्टिं प्रददाति। महाकुम्भमेलायाः ऐतिहासिक पृष्ठभूमौ स्थापितम् एतत् स्थानीय उद्योगानां सुस्थिर आचरणानां च प्रोत्साहनाय भारतस्य प्रतिबद्धतां प्रकाशयति। आहत्य 150 विक्रयकेन्द्राणि विशेषतया स्थापितानि सन्ति। येषु 98 केन्द्राणि विशेषतः खाद्योत्पादानां 54 च ग्रामोद्योग उत्पादानां कृते सन्ति। अस्यां प्रदर्शन्यां काश्मीरतः तमिलनाडुपर्यन्तं, महाराष्ट्रतः नागालैण्ड पर्यन्तं भारतस्य 20तोऽधिकानां राज्यानाम् उत्पादनानि दृश्यन्ते। संस्कृत एकांशतः कृष्णप्रसादोपाध्यायः। इंडोनेशिया मास्टर्स उत्तम 500ख्यायां बैडमिण्टन प्रतियोगितायाम् अद्य जकार्तानगरे पुरुष एकल स्पर्धायाः द्वितीये चरणे भारतस्य शीर्षस्थः क्रीडकः लक्ष्यसेनः जापान देशस्य केन्टा निशिमोतो इत्यनेन पराजितः अभवत् इति वार्ताः।